वार्तायां प्रतिबोधितां भगवतां नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुद्रां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वां संददामि भगवद्गीते भविद्वेषिणीम् ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ताय भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्त उपासते श्रद्धया परयोपेतस्ते मे युक्ततमा मतः। ये त्वक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं संयम्येन्द्रियग्रामं सर्वत्र गमचिन्त्यं समबुद्धयः ते प्राप्नुवन्ति मामेवं सर्वभूतहिते रताः। क्लेशोदकरस्तेषाम् अव्यक्ता गतिर्दुःखं देहवक्तिरवाप्यते।